श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 23-तमः सर्गः। मृतवानरजीवनम्। प्रतिप्रयाते काकुत्स्थे महेन्द्रः पाकशासनः अब्रवीत् परमप्रीतः राघवं प्राञ्जलिं स्थितम्। अमोघं दर्शनं राम तवास्माकं परन्तप प्रीतियुक्ताः स्म तेन त्वं ब्रूहि यन्मनसेच्छसि। एवमुक्तस्तु काकुत्स्थः प्रत्युवाच कृताञ्जलिः लक्ष्मणेन सह भ्रात्रा सीतया सह भार्यया। यदि प्रीतिः समुत्पन्ना मयि सर्वसुरेश्वर वक्ष्यामि कुरुते सत्यं वचनं वदतां वरा। मम हेतोः पराक्रान्ताः ये गतायमसादनं ते सर्वे जीवितं प्राप्य समुत्तिष्ठन्तु वानराः। मत्कृते विप्रयुक्ता ये पुत्रैर्दारैश्च वानराः मत्प्रियेष्वभियुक्ताश्च न मृत्युं गणयन्ति च। त्वत्प्रसादात् समेयुस्ते वरमेतदहं वृणे नीरुजो निर्व्रणांश्चैव सम्पन्नबलपौरुषान् गोलाङ्गूलांस्तथैवर्षान् द्रष्टुम् इच्छामि मानद। अकाले चापि मुख्यानि मूलानि च फलानि च नद्यश्च विमलास्तत्र तिष्ठेयुर्यत्र वानराः। श्रुत्वा तु वचनं तस्य राघवस्य महात्मनः महेन्द्रः प्रत्युवाचेदं वचनं प्रीतिलक्षणम्। महानयं वरस्तात त्वयोक्तो रघुनन्दन द्विर्मयानोक्तपूर्वं हि तस्मादेतद्भविष्यति। समुत्थास्यन्ति हरयः ये हतायुधिराक्षसैः रुक्षाश्च सह गोपुच्छाः निकृत्ताननबाहवः नीरुजो निर्व्रणाश्चैव सम्पन्नबलपौरुषाः। समुत्थास्यन्ति हरयः सुप्ता निद्राक्षये यथा। सुहृद्भिर्बान्धवैश्चैव ज्ञातिभिः स्वजनैरपि सर्व एव समेष्यन्ति संयुक्ताः परया मुदा। अकाले पुष्पशबलाः फलवन्तश्च पादपाः भविष्यन्ति महेश्वासा नद्यश्च सलिलायुताः। सव्रणैः प्रथमं गात्रैः संवृत्तैर्निर्व्रणैः पुनः ततः समुत्थिताः सर्वे सुप्त्वेव हरिपुङ्गवाः। बभूवुर्वानराः सर्वे किमेतदिति विस्मिताः ते सर्वे वानरास्तस्मै राघवायाभ्यवादयन्। काकुत्स्थं परिपूर्णार्थं दृष्ट्वा सर्वे सुरोत्तमाः ऊचुस्ते प्रथमं स्तुत्वा
स्तवार्हं सह लक्ष्मणं गच्छायोध्यां इतो वीरा विसर्जय च वानरान् मैथिलीं सान्त्वयस्वैनाम् अनुरक्तां तपस्विनीं शत्रुघ्नं च महात्मानं मातॄः सर्वाः परन्तप भ्रातरं पश्य भरतं त्वच्छोकाद्व्रतधारिणम् अभिषेचय चात्मानं पौरान् गत्वा प्रहर्षय एवमुक्त्वा तमामन्त्र्य रामं सौमित्रिणा सह विमानैः सूर्यसङ्काशैः हृष्टा जग्मुः सुरादिवम् अभिवाद्य च काकुत्स्थः सर्वांस्तांस्त्रिदशोत्तमान् लक्ष्मणेन सह भ्रात्रा वासम् आज्ञापयत् तदा ततस्तु सा लक्ष्मणरामपालिता महाचमूर्हृष्टजना यशस्विनी श्रिया ज्वलन्ती विरराज सर्वतः निशा प्रणीते वहि सीतरश्मिना इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 23-तमः सर्गः।